पंचमभूतप्रत्यशृणोतु पंचभूतो भवतु पंचभूतो हवैनामयसः तन्दा एतं पंचभूतगुं सन्तोः पंचभूतेक्ष्यादक्षरे परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयतः श्रीप्रसन्नगणपतिस्वामिनः इति पञ्चहारतिं दर्शयामि दशनान्तरं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर ఏడుకొండలవాడ వెంకటరమణ గోవింద అలవాట్లో పొరపాటుగా చేతు తగ్గండి ఓం భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः वागर्धारण संप्रक्तौ वागर्धस्तुतिरक्तये जगतस्पितरौ वन्दे पार्वती परमेश्वरौ श्रीप्रसन्नगणपतिस्वामिनः इति त्रिशूलहारतिं दर्शयामि दशनानन्तरं सुधाचरणीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर इंदिरारमण गोविंद हरि ओम इदं सर्पेभ्यो हविरस्वदुष्टम् आश्लेषायेषामनयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासोऽहममानमिष्ठाः एनो जने सूर्यस्यापि सर्पाः एदिनं देवीमनुसञ्चरन्ति येषामाश्लेषानुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमच्युहोमि श्रीप्रसन्नगणपतिस्वामिने नमः इति नागहारतिं दर्शयामि दशनानन्तरं सुधाचरणीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर जय रमण गोविंद हरि साम्बानन्दप्रदानन्दीश्वरास्तुभ्यं साम्बानन्दप्रदायको शिवस्य दर्शनां देहि अनुज्ञां देहि मे प्रभो तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दः प्रचोदयात् वाहनं वृषभोजस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वराराय नमो नमः श्रीप्रसन्नगणपतिस्वामिनः इति वृषभहारतिं दर्शयामि दशनानन्तरं सुधाचरणीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव नन्दीश्वरः मन गौमारी मन गाँव के शेर गौमारी मन शांत मले दी सेवा मारी मन गाँव के शेर गौमारी ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दः प्रचोदयात् श्रीप्रसन्नगणपतिस्वामिने नमो नमः वाहनं मूषिकहारतिं दर्शयामि दशनानन्तरं सुधाचरणीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर जय विघ्नेश्वर महाराज की मूषिकवाहन जय बोलो।